नमस्ते रुद्रमन्यव उतोत इखवे नमः। वाव्यामुत ते नमः। जाते रुद्रशिवा तनूरघोरा पापकासिनि तया न सन्वासन्तमया गिरिसन्त विचाकसीः जामिखुं गिरिसन्तास्ते विवर्चस्तवै शिवाङ्गिरित्रितां कुरु माहि गुंसीः पुरुखं जगता शिवेन वचसा त्वा गिरिसाचा वदामसि यथा नः सर्वविजगदयस्मकुं सुमना असता अद्य वोचदधिवक्ता प्रथमो देव्यो विकता अहिंस सर्वाञ्जम्भयन् सर्वांश्च धातु धान्यो धराचीः परासु वा असौ जस्ताम्रो अरुणौ तपब्रुः सुमङ्गलः धीचेन गुं रुद्रा अभितो दिक्षु श्रिताः सहस्रसो वैकाग्रीडईमहि असोजो वस्रवति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदार्जः अदृष्टो मिडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षा यमीटुखे अथो जे अस्य सत्त्वानो हन्तिभ्यो करं नमः। प्रमुञ्च धन्वनस्तमुभयोराज्ञोर्जामा जासते हस्त इखवः पराता भगवो वपाभिजं धनुः कपर्दिनो विशल्यो माणवा उत अन्ये सनस्य जा इखव आपुरस्य निखङ्गतिः जातेः त्रिमीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्तमयस्मया परिभुजा परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अतो ज इपुदिस्तवारि अस्मिन्नदेहितं मा अवदत्यधनुषवगुं सहस्राक्षशते कुदि निशीर्षशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधाय नाथताय कृष्णवे उभाभ्यां मुतते नमो भाव्यां तव धन्वने मानो महन्तमुतमानो अर्वतं मान उक्षन्तमुतमानुक्षितं मा मानो वदिः पितरं मोतमातरं मानः प्रियास्तन्नो रुद्ररीरिखः मानस्तोके तनये मान आयुखि मानो गोकुमानो अस्वे कुरीरिखः।